श्री आंजनेय स्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रम् सर्वभयापहम् सर्वकामप्रदम् नृणाम् हनुमत् स्तोत्रमुत्तमम्। तप्त काञ्चन संकासम् नानारत्न विभूषितम् उद्ददालार्कवदनम् त्रिनेत्रम् कुण्डलोज्ज्वलम् मौञ्जी कौपिन संयुक्तम् हेमयज्ञोपवीतिनम् पिङ्गलाक्षम् महाकायम् टङ्कशैलेन्द्रधारिणम् शिखानिक्षिप्तबालाग्रम् मेरुशैलाग्रसंस्थितम् मूर्तित्रयात्मकम् पीनम् महावीरम् महाहनुम् हनुमन्तम् वायुपुत्रम् नमामि ब्रह्मचारिणम् त्रिमूर्त्यात्मकमात्मस्थम् जपाकुसुमसन्निभम् नानाभूषणसंयुक्तम् आञ्जनेयम् नमाम्यहम् पञ्चाक्षरिस्थितम् देवम् नीलनीरदसन्निभम् पूजितम् सर्वदेवश्च राक्षसान्तम् नमाम्यहम् अचलद्युतिसङ्कासम् सर्वालङ्कारभूषितम् षडक्षरिस्थितम् देवम् नमामि कपिनायकम् तप्तस्वर्णमयम् देवम् हरिद्राभम् सुरार्चितम् सुन्दरम् साब्जनयनम् त्रिनेत्रम् तम् नमाम्यहम् अष्टाक्षराधिपम् देवम् हीरवर्णसमुज्ज्वलम् नमामि जनतावन्ध्यम् लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासम् दशवर्णात्मकम् विभुम् जटाधरम् चतुर्बाहुम् नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकम् कुन्तधारिणम् अङ्कुशम् च दधानम् च कपिवीरम् नमाम्यहम् त्रयोदशाक्षरयुतम् सीता दुःखनिवारिणम् पीतवर्णलसत्कायम् भजे सुग्रीवमन्त्रिणम् मालामन्त्रात्मकम् देवम् चित्रवर्णम् चतुर्भुजम् पाशाकुशाभयकरम् धृट्टङ्कम् नमाम्यहम् सुरासुरगणः सर्वः संस्तुतम् प्रणमाम्यहम् एवं ध्याये नरो नित्यम् सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितम् कार्यम् शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रम् सर्वभयापहम् सर्वकामप्रदम् नृणाम् हनुमत् स्तोत्रमुत्तमम्। तप्त काञ्चन संकासम् नानारत्न विभूषितम् उद्ददालार्कवदनम् त्रिनेत्रम् कुण्डलोज्ज्वलम् मौञ्जी कौपिन संयुक्तम् हेमयज्ञोपवीतिनम् पिङ्गलाक्षम् महाकायम् टङ्कशैलेन्द्रधारिणम् शिखानिक्षिप्तबालाग्रम् मेरुशैलाग्रसंस्थितम् मूर्तित्रयात्मकम् पीनम् महावीरम् महाहनुम् हनुमन्तम् वायुपुत्रम् नमामि ब्रह्मचारिणम् त्रिमूर्त्यात्मकमात्मस्थम् जपाकुसुमसन्निभम् नानाभूषणसंयुक्तम् आञ्जनेयम् नमाम्यहम् पञ्चाक्षरिस्थितम् देवम् नीलनीरदसन्निभम् पूजितम् सर्वदेवश्च राक्षसान्तम् नमाम्यहम् अचलद्युतिसङ्कासम् सर्वालङ्कारभूषितम् षडक्षरिस्थितम् देवम् नमामि कपिनायकम् तप्तस्वर्णमयम् देवम् हरिद्राभम् सुरार्चितम् सुन्दरम् साब्जनयनम् त्रिनेत्रम् तम् नमाम्यहम् अष्टाक्षराधिपम् देवम् हीरवर्णसमुज्ज्वलम् नमामि जनतावन्ध्यम् लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासम् दशवर्णात्मकम् विभुम् जटाधरम् चतुर्बाहुम् नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकम् कुन्तधारिणम् अङ्कुशम् च दधानम् च कपिवीरम् नमाम्यहम् त्रयोदशाक्षरयुतम् सीता दुःखनिवारिणम् पीतवर्णलसत्कायम् भजे सुग्रीवमन्त्रिणम् मालामन्त्रात्मकम् देवम् चित्रवर्णम् चतुर्भुजम् पाशाकुशाभयकरम् धृट्टङ्कम् नमाम्यहम् सुरासुरगणः सर्वः संस्तुतम् प्रणमाम्यहम् एवं ध्याये नरो नित्यम् सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितम् कार्यम् शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रम् सर्वभयापहम् सर्वकामप्रदम् नृणाम् हनुमत् स्तोत्रमुत्तमम्।
तप्त कांचन संकासं नानारत्न विभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकम्पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरिस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चन संकासं नानारत्नविभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकम्पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरिस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चन संकासं नानारत्नविभूषितं उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं
टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरिस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरिस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं
नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरिस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चनसङ्कासं नानारत्नविभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरिस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चनसङ्कासं नानारत्नविभूषितं उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरिस्थितं देवं
नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनं अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम् सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चनसङ्कासं नानारत्नविभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम् सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं तप्तकाञ्चनसङ्कासं नानारत्नविभूषितम् उद्ददालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं
तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम् सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। इति श्री आञ्जनेयस्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते